श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्भाजिनीपते धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ भ्रातरग्निं भ्रातरिन्द्रगं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातर्जितं भूषणं ब्रह्मणस्पतिं भ्रातर्जितभगमुग्रगं हुवेम भ्रातः सोममतरुद्रगं हुवेम वयं पुत्रमदितेर्यो विधर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरच्युत राजा सिद्ध्यं मगं वक्षेभ्यः मघप्रणेधर्मघः सत्यराजः मघेमान्धियमुतपदतन्नः मघप्रणो जनयुगो विरश्वैः मघप्रर्वन्तस्यामः उदेदानीं भगवन्तस्यामः उत प्रबुद्धोतमध्येन्नः उतोदिता भगवन् सूर्यश्च वयं देवानागुं सुमतौ श्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तस्यामः त्वं त्वा भगः सर्वहिज्यो हविमि क्षणो भगपुर एताववेह समद्भरा योषसो नमन्था ददिग्घरावे भषुचये भदाय अर्वाचीर्णं वसुभिदं वहन्नः रसमिवाश्वाभाजिना वहन्तोरश्वावतेर्गौमतेर्नौशासः वीरमधेर्सदमुच्छन्तु भद्राः धृतं दुहानागं विश्वतप्रवीणाः यूयं पादस्वस्तिभिः सदानः यो माहाग्नेर्भागिरगुं सन्तमता भागुं शुकीर्षति अभागमग्ने तं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति यहेवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वाग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति
एवं भेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत् संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं भेद योऽप्सुनाभं प्रतिष्ठितां भेद प्रत्येव तिष्ठति राजाधिराजाय प्रसीयसाहिने नमो भयं वैः श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यम् कामेश्वरो वैः श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशो हरेण नाकं निहितं गुहायां विभ्राजते तद्यतयोऽभिशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् सन्न्यासयोगात् न्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले हरामृतात् परिमुच्यन्ते सर्वे वक्रं विभापं परमेश्वभूतं तत्पुण्डरीकं पुरमत्यसघस्थम् तत्रापि सघ्रं गगनं विशोखस्तस्मिन् यथन्तस्तदुपासितव्यम् ओ वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 स्वस्ति प्रजाभ्यां परिपालयन्तां न्यायेन मार्गेण महीं महिषाः वो ब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम् शम्भुकुमारा गौरीतनया शम्भुकुमारा गौरीतनया शम्भुकुमारा गौरीतनया शम्भुकुमारा गौरीतनया गजानन तनया जय जय गजानन तनया जय जय गजानन
सदाशिव चन्द्रशेखर शङ्कर सदाशिव चन्द्रशेखर साई शङ्कर
शेष शयना नारायण सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की।